श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् यदिदं शृणुयात् नित्यं यच्चापि परिकीर्तयेत् न सुखं प्राप्नुयात् किञ्चित् सौमुद्रेण च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमुद्रस्य शूद्रस्य वाप्नुयात् धर्मादि प्राप्नुयात् धर्ममर्थादि चाप्नुयात् कामानवाप्नुयात् कामी प्रदादि चाप्नुयात् प्रजाः भक्तिमान् यस्ततोत्थाय शुचिसद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतं प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयं प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं केदश्च विन्दति भवत्वरोगो धृतिमान् बलरूपगुणान्वितः रोगात्तो मुच्यते रोगान् बन्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नः